स्वाहैतमनुमन्तै जाते हेतिर्विनष्टं हस्ति भगवते धनो तय्यासान्य सप्तोः संप्रयज्ञं महापरिभज स्वाहैतमनुमन्तै ॐ परित्यजनायतिरस्मानुरक्तो विश्वतो अतोज्जहयसुहोधिस्तत्ताहरेः अस्मिन् स्वाहैतमनुमन्तै अवतत्तधरष्टं सहस्रासनस्तुते विसर्जसञ्जानमगाः सेवन्नासमना भवः स्वाहैतमनुमन्तै नमस्ते आयुधाय युधाय तदाय धुष्णवे उभाभ्यामुत्पत्ति नमो बाहुभ्यामधनन्ये स्वाहैतमनुमन्तै मानवहं तमुतमान अरभक्तं मानव उच्चत्रमुतमान उच्चत्रं स्वाहैतमनुमन्तै मानवहवदेः विजर्गभूतमहतमानाः प्रियस्तद्विरुद्धाविनिस्स स्वाहैतमनुमन्तै मानस्तत्यतनयमान आयस्यमानवस्यमानाः अस्वेश्वरिनिस्साह हविस्मन्वाचरसत्वाहवामहि स्वाहैतमनुमन्तै ॐ हुं हनुमन्ताय स्वाहैतमनुमन्तै ॐ हुं हनुमन्ताय स्वाहैतमनुमन्तै ॐ हुं हनुमन्ताय स्वाहैतमनुमन्तै ॐ हुं हनुमन्ताय स्वाहैतमनुमन्तै ॐ नमो भगवते विचित्र वीर हनुमन्तो ख्रुं ख्रुं चतुर्मुखबन्धनलङ्काप्रसाद प्रसादभञ्जनाय ह्रीं स्वाहैतमनुमन्तै ॐ नमो भगवते विचित्र वीर हनुमन्ते ख्रुं ख्रुं चतुर्मुखबन्धनलङ्काप्रसादभञ्जनाय ह्रीं स्वाहैतमनुमन्तै ॐ नमो भगवते विचित्र वीर हनुमन्ते ख्रुं ख्रुं चतुर्मुखबन्धनलङ्काप्रसादभञ्जनाय ह्रीं स्वाहैतमनुमन्तै ॐ नमो भगवते विचित्र वीर हनुमन्ते ख्रुं ख्रुं चतुर्मुखबन्धनलङ्काप्रसादभञ्जनाय ह्रीं स्वाहैतमनुमन्तै ॐ नमो भगवते विचित्र वीर हनुमते ख्रुं ख्रुं चतुर्मुखबन्धनलङ्काप्रसादभञ्जनाय ह्रीं स्वाहा इदं ॐ नमो भगवते विचित्र वीर हनुमते ख्रुं ख्रुं चतुर्मुखबन्धनलङ्काप्रसादभञ्जनाय ह्रीं स्वाहा इदं ॐ नमो भगवते विचित्र वीर हनुमते ख्रुं ख्रुं चतुर्मुखबन्धनलङ्काप्रसादभञ्जनाय ह्रीं स्वाहा इदं ॐ हनुमन्ताय स्वाहा इदं ॐ हनुमन्ताय स्वाहा इदं ॐ रुद्रात्मक हनुमन्ते रुद्रात्मक हुं फट् स्वाहा इदं हनुमन्ताय ॐ हनुमन्ते रुद्रात्मकाय हुं फट् स्वाहा इदं हनुमन्ताय ॐ हनुमन्ते रुद्रात्मकाय हुं फट् स्वाहा इदं हनुमन्ताय ॐ शं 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 सिद्धिनाथ प्रणमति सरसंग वायुपुत्रचरं स्वाहा इदं हनुमन्ताय ॐ बं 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 विश्वरूप ह ह ह शिक्षंगर्जितं वेगचक्रं स्वाहा इदं हनुमन्ताय ॐ तं तं त्रयोजनाथ तपति दिनकरगतं त्रिनेत्र स्वरूपं स्वाहा इदं हनुमन्ताय ॐ पं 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 कर्पवस्यं कमलमदहरं साकीर्तिकाररूपं स्वाहा इदं हनुमन्ताय ॐ रं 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 रामदूताः हरणगतगतं रावणछेदगच्छा स्वाहा इदं हनुमन्ताय ॐ बं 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 बालरूपं नतगिरिसंसंतं पित्तं सूर्यबिम्बं स्वाहा इदं हनुमन्ताय ॐ बं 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 मन्त्रसिद्धिं कपितुलतिलकं मर्दनकसाकिनेन स्वाहा इदं हनुमन्ताय ॐ हुं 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 कारविज्यं हनति हनुमतं हन्यते शत्रुशै स्वाहा इदं हनुमन्ताय ॐ दं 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 दीर्घरूपं धरकरशिखरं पातिवैभयादं स्वाहा इदं हनुमन्ताय ॐ ॐ ॐ उचातितंगवैशकलं स्वाहा इदं हनुमन्ताय ॐ क्षं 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 क्षिप्य वेगं गुणमति चचरधिं स्वाहाञ्जलि स्वाहा इदं हनुमन्ताय ॐ क्षं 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 क्षेमतप्तं धनहोरोहद्रगममुच्चक्षेः बिम्बकारकं स्वाहा इदं हनुमन्ताय ॐ तं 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 कालदुष्टं जलनिधिधरणं रक्षसानकविनाशि स्वाहा इदं हनुमन्ताय ॐ दक्षश्रेष्ठवेदेन्द्रभुवनचरतं प्राणिन प्राणरूपं स्वाहा इदं हनुमन्ताय ॐ ह्रां ह्रां ह्रें हां। हास्यतत्त्वं त्रिभुवनरजगदैवतं सर्वभूते स्वाहैदं हनुमन्ताय ओं ध्रुवानचत्रयाणफणिभुवनगधारं व्यापकमायरूपं स्वाहैदं हनुमन्ताय ॐ त्वं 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 वेददत्तं बहुचैयजुष्यं सामचार्तव्यरूपं स्वाहैदं हनुमन्ताय ॐ तं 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 क्रन्दनहतमनुकमलकरे रक्षसाररूपं स्वाहैदं हनुमन्ताय ॐ फं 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 खड्गहस्तं झटितभुवदले त्रोटं नागपाशं स्वाहैदं हनुमन्ताय ॐ ॐ ॐ ओंकाररूपं त्रिभुवनपविदं देवमन्त्राधिमन्त्रं स्वाहैदं हनुमन्ताय ॐ संग्रामे संसपद्ये जलनिधिधरणिं सिंह सरफे स्वाहैदं हनुमन्ताय ॐ राजद्वारचमार्गे गिरिगुहोजवरेचुस्वरकण्डनेव स्वाहैदं हनुमन्ताय ॐ भूतप्रदाननित्यग्रहगमविषयसाकिण्डिडाकिनीना स्वाहैदं हनुमन्ताय ॐ देशं विश्वप्रकानकजरः स्वाहैदं हनुमन्ताय ॐ हुं हनुमन्ताय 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 स्वाहैदं हनुमन्ताय ॐ भूर्भुवस्सुः अर्घ्यादि पितृगणेभ्यो स्वाहैदं अर्घ्यादि पितृगणेभ्यो ॐ भूर्भुवस्सुः अर्घ्यादि सप्तवासनेभ्यो स्वाहैदं सप्तवासनेभ्यो ॐ भूर्भुवस्सुः प्रतिपदादि पञ्चदशतिथिभ्यो स्वाहैदं तिथिभ्यो ॐ भूर्भुवस्सुः शयादि सप्तविंशति नक्षत्रेभ्यो स्वाहैदं नक्षत्रेभ्यो ॐ भूर्भुवस्सुः मेषादि द्वादशराशिभ्यो स्वाहैदं द्वादशराशिभ्यो ॐ भूर्भुवस्सुः विष्णुपादि सप्तविंशति जगद्भ्यो स्वाहैदं जगद्भ्यो ॐ भूर्भुवस्सुः एकादशकरणेभ्यो स्वाहैदं एकादशकरणेभ्यो ॐ भूर्भुवस्सुः रवित्रिंशद्भ्यो स्वाहैदं त्रिंशद्भ्यो ॐ भूर्भुवस्सुः विष्णुवादि पञ्चदेवताभ्यो स्वाहैदं पञ्चदेवताभ्यो ॐ भूर्भुवस्सुः चतुष्षष्टिजोगिनीभ्यो स्वाहैदं चतुष्षष्टिजोगिनीभ्यो ॐ भूर्भुवस्सुः प्रभवादि षष्टिसंवत्सरेभ्यो स्वाहैदं संवत्सरेभ्यो ॐ भूर्भुवस्सुः अष्टवसुभ्यो स्वाहैदं अष्टवसुभ्यो ॐ भूर्भुवस्सुः पक्वादि दशविशभ्यदेभ्यो स्वाहैदं विशभ्यो देवेभ्यो ॐ भूर्भुवस्सुः अर्यमादि पितृगणेभ्यो स्वाहैदं पितृगणेभ्यो ॐ भूर्भुवस्सुः पृथिव्यादि पञ्चमहाभूतेभ्यो स्वाहैदं महाभूतेभ्यो ॐ भूर्भुवस्सुः वसन्तादि षड् ऋतुभ्यो स्वाहैदं षड् ऋतुभ्यो ॐ भूर्भुवस्सुः द्वादशमासेभ्यो स्वाहैदं द्वादशमासेभ्यो ॐ भूर्भुवस्सुः अर्धमासेभ्यो स्वाहैदं अर्धमासेभ्यो ॐ भूर्भुवस्सुः अनन्तादि अष्टकोलानागेभ्यो स्वाहैदं नागेभ्यो ॐ भूर्भुवस्सुः पद्मादि नागपत्नीभ्यो स्वाहैदं नागपत्नीभ्यो ॐ भूर्भुवस्सुः असिन्तङ्गादि अष्टभैरवेभ्यो स्वाहैदं अष्टभैरवेभ्यो ॐ भूर्भुवस्सुः अग्नि अन्तरिक्षाय स्वाहैदं अग्नि अन्तरिक्षाय ॐ भूर्भुवस्सुः एकादशरुद्राय स्वाहैदं एकादशरुद्राय ॐ भूर्भुवस्सुः द्वादशादित्याय स्वाहैदं द्वादशादित्याय ॐ भूर्भुवस्सुः गङ्गादिनदीभ्यो स्वाहैदं नदीभ्यो ॐ भूर्भुवस्सुः लवणादि सप्तसमुद्रेभ्यो स्वाहैदं सप्तसमुद्रेभ्यो ॐ भूर्भुवस्सुः मेर्वादि अष्टपर्वतेभ्यो स्वाहैदं अष्टपर्वतेभ्यो ॐ सनकादि सप्तऋषिभ्यो स्वाहैदं सप्तऋषिभ्यो हरिः ओं संपुष्टमवतमगदेवी दुर्गयायुधमानिरवदिष्टं प्रदामानिरवदिष्टं पत्र रवैतं वर्षपृथिव्याः स्वाहैदं दुर्गादेवी ओं संपुष्टमवतमगदेवी दुर्गयायुधमानिरवदिष्टं प्रदामानिरवदिष्टं पत्र रवैतं वर्षपृथिव्याः स्वाहैदं दुर्गादेवी ओं संपुष्टमवतमगदेवी दुर्गयायुधमानिरवदिष्टं प्रदामानिरवदिष्टं पत्र रवैतं वर्षपृथिव्याः स्वाहैदं दुर्गादेवी चञ्चदेवी ओं संपुष्टमवतमगदेवी दुर्गयायुधमानिरवदिष्टं प्रदामानिरवदिष्टं पत्र रवैतं वर्षपृथिव्याः स्वाहैदं दुर्गाय चण्डिदेवी नमः। ओं संपुष्टमवतमगदेवी दुर्गयायुधमानिरवदिष्टं प्रदामानिरवदिष्टं पत्र रवैतं वर्षपृथिव्याः। स्वाहा दुर्गाय चण्डिरवे नमः। ओम संकष्टमपदपगे देवी दुर्गे आयुर्मानिर्वदिष्ठं प्रदामानिर्वदिष्ठं अत्र रमेतं तस्मा पृथिव्याः स्वाहा दुर्गाय चण्डिरवे नमः। ओम संकष्टमपदपगे देवी दुर्गे आयुर्मानिर्वदिष्ठं प्रदामानिर्वदिष्ठं अत्र रमेतं तस्मा पृथिव्याः स्वाहा दुर्गाय चण्डिरवे नमः। हरे ओम। ओम भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गदेवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा गायत्री देवी नमः। ओम भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गदेवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा गायत्री देवी नमः। ओम भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गदेवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा गायत्री देवी नमः। ओम सहस्रधिनिशापुरुषः सहस्राक्ष सहस्रपाद स्वभूमि विश्वतो मृत्वात्कतिष्ठसांगलम् स्वाहा नारायणाय। ओम सहस्रधिनिशापुरुषः सहस्राक्ष सहस्रपाद स्वभूमि विश्वतो मृत्वात्कतिष्ठसांगलम् स्वाहा नारायणाय। ओम सहस्रधिनिशापुरुषः सहस्राक्ष सहस्रपाद स्वभूमि सर्वतो मृत्वात्कतिष्ठसांगलम् स्वाहा नारायणाय। हरे ओम सर्वमंगलमंगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमस्तुते स्वाहा इष्टदेवताय। ओम सर्वमंगलमंगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमस्तुते स्वाहा इष्टदेवताय। ओम सर्वमंगलमंगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमस्तुते स्वाहा इष्टदेवताय। ओम अम्बे अम्बिके अम्बालिके नमः वैदिकश्चन शाश्वत भद्रिकं बिल्लवासिनी स्वाहा अंबिकाय। ओम भूर्भुवस्सुः अंबिकाय स्वाहा अंबिकाय। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय। ओम रंगरामाय स्वाहा रामाय। ओम रामतरकाय स्वाहा रामतरकाय। ओम बटुकभैरवाय स्वाहा बटुकभैरवाय। ओम हयग्रीवाय स्वाहा हयग्रीवाय। ओम वराहाय स्वाहा वराहाय। ओम नृसिंहाय स्वाहा नृसिंहाय। हरे ओम क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय जगन्नाथाय स्वाहा जगन्नाथाय। ओम नमो भगवते वासुदेवाय स्वाहा बलदेवाय। ओम ह्रीं सुभद्राय स्वाहा सुभद्राय। ओम शं सुदर्शनाय स्वाहा सुदर्शनाय। हरे ओम।